ध्यायामि ध्यान समर्पयामि आवाहयामि आसनं समर्पयामि पूर्वं प्रणाम स्वागत प्रतिमा स्थापना अभिमुखीकरण मुद्रा प्रदर्श्य हृदयाय नमः जरदेवाधिकादीपषडो कवचायो नेत्राभ्यां भूषणो अस्त्राय फटो नाभो मेघने जङ्घयोः पादयोः मूर्ध्नि नेत्रयोः मुखे हृदये च हृदयाय नमः जरदेवाधिकाय फटो कवचायो नेत्राभ्यां भूषणो अस्त्राय फटो किरीटा कुण्डला वनमाला श्रीवत्सा कौस्तुभ चक्र शंख पद्मा गदा पादाग्रे गरुड़ मुद्रांच प्रदर्शयन् हस्तयोः अर्घ्यं समर्पयामि पादयोः पाद्यं समर्पयामि तिरुमुखमण्डले त्रिवारं शुद्ध आचमनीयं समर्पयामि औपचारिकेण स्नानं समर्पयामि ओम बहिष्ठामदवस्तानवोज्जयदधातना महेरणा जजक्षते स्नानानन्तरं सिद्धाचमनीयं समर्पयामि वस्त्रार्धो अक्षतान् समर्पयामि इमं वस्त्राणि वसावसाधे द्वोरच्छिद्र मन्दवो हसर्गाः अवाचरतमदतानि विश्वार्तेन मित्रा वरुणा सचेते वस्त्रयुग्मं समर्पयामि ऊर्ध्वबन्धान् धारयामि उपवेदं समर्पयामि दिव्यश्रीगन्धं धारयामि ॐ गन्धद्वारां जराधरशान् नित्यपुष्टाङ्करेषणे ईश्वरीं सर्वभूतानां दामिहोपक्वदे श्रियो हरिद्राचूर्णं समर्पयामि कुङ्कुमादिपरिमलद्रव्याणि समर्पयामि अधा पुष्पैः पूजयामि ॐ అందరూ ఓం గోవిందాయ నమః అనుకుంటూ ఉన్నాడు. ఓం కేశవాయ నమః, ఓం నారాయణాయ నమః, ఓం మాధవాయ నమః, ఓం గోవిందాయ నమః, ओम विष्णवे नमः, ओम मधुसूदनाय नमः, ओम त्रिविक्रमाय नमः, ओम वामनाय नमः, ओम श्रीधराय नमः, ओम ऋषिकेशाय नमः, ओम पद्मनाभाय नमः, ओम दामोदराय नमः, ओम संकर्षणाय नमः, ओम वासुदेवाय नमः, ओम प्रद्युम्नाय नमः, ओम अनिरुद्धाय नमः, ओम पुरुषोत्तमाय नमः, ओम अधोक्षराय नमः, ओम नारसिंहाय नमः, ओम अच्युताय नमः, ओम जनार्दनाय नमः, ओम उपेन्द्राय नमः, ओम हरये नमः, ओम श्रीकृष्णाय नमः, ओम श्रीकृष्ण परब्रह्मणे नमः। ओम दीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि अत्रोपस्थित अमृतभाग नैवेद्యం నివేదయామి। అందరూ కళ్ళు మూసుకోండి, స్వామివారికి నైవేద్యం జరుగుతుంది। ఓం దేవస్యద్భాగమిదః ప్రథమేష్వినోర్బాహుభ్యాం పూష్ణోహస్తాభ్యామాదదే మధ్యే మధ్యే పానీయం సమర్పయామి उत्तराभूषणं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि ताम्बूलं समर्पयामि अथा अतो देवा वन्दनाजतो विष्णुरविचक्रमे पृथिव्या सप्तदामवेः ताम्बूलं समर्पयामि अथा मङ्गलनीराजन दीपपूर्वाङ्गभूतौ चतुर्वेदः वेदेतिहास पुराण स्तोत्र दिव्य प्रबंधादि नवधारया तोषप्रथमतः ऋग्वेदमवधारया అరుణపాల్ ఋగ్వేదం స్వామి వారికి చక్కగా చతుర్వేదాలు అలాగే రామాయణము మహాభారతము ఇతిహాసాలు ఇత్యాదివన్నీ భగవద్గీత సుదర్శన శతకము విష్ణు సహస్రనామము ఇత్యాది అనేక రకాలైనటువంటి విన్నపాలు స్వామి ముందర కూర్చొని చదువుతారు। చక్కగా అందరూ నమస్కారం చేసుకుని ఆ యొక్క సహస్ర దీపాలంకరణ దర్శించుకోవలసిందిగా సూచన। ఓం अग्निमीले पुरोहितै यज्ञस्य देवमर्पितो होतारं रत्नधाताममो हरिः ॐ स्वस्ति यजुर्वेदमवधारय अलब्बार् यजुर्वेद ॐ घोषदसि प्रत्युष्टगो रक्ष प्रत्युष्टाराजप्रेदमगा धृषणा बर्हिरच्छमनुना कृता स्वधजा विदष्टा तदा वहन्ते
कवच पुरस्तात् देवानां परिषोदमज विष्णोस्तुपोति विष्णो गवां भागो देवस्य प्रागविदः प्रासावे यस्मिन्नोर्बाहुभ्यां भूष्णोहस्ताभ्यां माददे ओम स्वस्ति सामवेद प्रिया सामवेदमवधारजा अरुणब्बार सामवेद ओम अग्नायाय विददे गृणानो हव्यदातदे निहोदा सत्सि बर्हिदे हरे ओम स्वस्ति अधर्ववेद प्रिया अधर्ववेदमवधारजा अरुणब्बार अधर्ववेद ओम शन्नो देवीर्भिर्दधापो भवन्तु पीतदे संयोरभिस्रवन्तुनः ओम स्वस्ति इतिहासे श्रीमद् रामायणमवधारया अर्णपाठ श्रीमद् रामायण मानिषाद प्रतिष्ठात्वमगमः शाश्वती समाः यत्क्रौञ्च मिथुनादेकमबधेः काममोहितं मानिषाद प्रतिष्ठात्वमगमः शाश्वती समाः यत्क्रौञ्च मिथुनादेकमबधेः काममोहितं ओम स्वस्ति श्रीमद्भगवद्गीतामवधारया ज्ञानं येषां नाशितमात्मनि तेषामादित्यवत् ज्ञानं प्रकाशयति तत्परं यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनाः सजत्प्रमाणं कुरुते लोकस्तदनुवर्तते ओम स्वस्ति श्री विष्णुसहस्रनाम